श्रीस्वामी समर्थ जय जय स्वामी समर्थ अष्टमी ते अमावस्या सेवा या दरम्यान आपल्याला काही सेवा करायची आहे रोज संध्याकाळी उजव्या हातामध्ये पिवळी मोहरी घ्यायची सोबत रक्षा घ्यावी किंवा अगरबत्तीचा अंगारा घ्या पिवळी मोहरी जर आपल्याला नाही उपलब्ध झाली तर फक्त रक्षा घ्यावी श्री स्वामी समर्थ हा षडाक्षरी मंत्र एकशे आठ वेळा पठण करायचा म्हणजेच माळ पठण करायचा त्यानंतर एक वेळा वल्गासुक्त आणि एक, एक वेळा कालभैरवाष्टक आपण अकरा वेळा जर वल्गा सुक्त आणि कालभैरव अष्टक मनोभावे पठन केलं तर अति उत्तम नाही शक्य झालं दोन्ही स्तोत्र एक एक वेळा पठन करा अथर्व वेदोक्त वल्गा सुक्त यांत्रे चक्रुरामे पात्रे या चक्रु मिश्र धाने आमे मासे कृत्यायाम चक्रु पुन प्रतिहरामिता यांत्रे चक्रु कृकवा कावजे वाम याम पुरिरिणी अव्यांते कृत्याम याम चक्रु पुन प्रतिहरामिता यान्ते चक्रुरेकषके पशुनामो भयाधति गर्धवे कृत्यां यां चक्रुः पुनः प्रतिहरामितां यान्ते चक्रुर्मूलायां वल्गं वा न राज्ञां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामितां यान्ते चक्रुर्हपते पूर्वाग्नावतदुश्चिता शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामितां यान्ते चक्रुसभायां या चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रो पुनः प्रतिहरामितां यान्ते चक्रु सेनायां यां चक्रु ऋष्वायुधे दुन्दुमौ कृत्यां यां चक्रोः पुनः प्रतिहरामितां यान्तीं कृत्यां उपे वदधू श्मशाने वा निशक्रु सज्जनी कृत्यां यां चक्रो पुनः प्रतिहरामितां यान्ते चक्रु पुरुषास्ते अग्नो शङ्कुसुके चयां भोकं निर्दाहं त्रव्यादं पुनः प्रतिहरामिताम् अपतेन जभारेण ताम् पथिता प्रहन्वसे अधिरो मर्या धीरे जभाराचित्या यश्चकार न शशात कर्तुम् शश्रे पादमङ्गुरीम् चकार भद्रमस्मभ्यम् भवध्याम् कृत्याम् प्रोतम् वल्गीनम् मूलीनम् शपतेयम् किङ्ग्रस्तम् हन्तु महता वदनाग्निर्विद्धत् वत्सया काल भैरव स्तोत्र शिवहर शङ्कर नमामि शङ्कर शिवशङ्कर शम्भो हे गिरिजापति भवानि शङ्कर शम्भो देवराजसेव्यमानपावनाङ्गिपङ्कजं ज्यालयन्यसूत्रमेन्दुशेखरं कृपाकरं नारदादियोगिरुन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवम्बजे भानुकोटिभस्वरं भवद्दितारकं परं नीलकण्ठमिप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्ष शोलमक्षरं काशिकापुराधिनाथ कालभैरवम्बजे शोलटङ्कपाशदण्डपाणिमादिकारम् श्यामकायमादिदेवमक्षरं निरामयम् काशिकापुराधिनाथ कालभैरवंभजेदायकम् भक्तवत्सम् विग्रहम् विनिक्वणन् मनोज्ञहे मकिङ्किनीलसत्कटिं काशिकापुराधिनाथ कालभैरवंभजे धर्मसेतुपालकम् अधर्म मार्गनाशकम् कर्मपाशमोचकम् विभुम् णवर्णशेषपाशोभिताङ्गमण्डलम् काशिकापुराधिनाथ भजे रत्नपादुका प्रभाभिरामपामं द्वितीयमिष्ट दैवतं निरञ्जनम् मृत्युदर्पनाशनम् करालभ्रष्टमोक्षणम् का काशिकापुराधिनाथ कालभैरवं भजे अट्टहास भिन्न पद्मजाण्डकोश सन्तती दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धनम् का काशिका पुराधिनाथ भजे भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकम् विभुं नितिमार्गकोविदं पुरातनम् जगत्पतिं काशिकापुराधिनाथ कालभैरवंभजे कालभैरवष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोपदैन्यलोभकोपतापनाशनं ते प्रयाति कालभैरवाङ्म्रिसन्निधिं ध्रुवम् शंकराचार्यम श्री, श्री, श्री स्वामी समर्थ पिवळ्या मोहरीवरची ही सेवा झाल्यानंतर पिवळी मोहरी आणि रक्षा आपल्या घरामध्ये चौफेर चारही कोपऱ्यांमध्ये पसरून टाकायची पुन्हा देवघराजवळून बसायचं उजव्या हातामध्ये दोन कमळ गाट्याचे मणी घ्यायचे या मण्यांवरती आपण मंत्र पठन करणार आहोत प्रथम श्री स्वामी समर्थ हा मंत्र एकशे आठ वेळा पठन करायचा नंतर षोडशी मंत्र सोळा वेळा आणि नंतर कमलात्मक मंत्र एकशे आठ वेळा पठन करायचा षोडशी मंत्र सोळा वेळा हस कैलहि हसक्री सकल हिंग ह्री कैलहि हसकह सकल हि ह्री हिं हसकलरिं सकलं केलरिं हसकलरिं सकलरिं रिं केलिं हसकलरिं सकलिं रिं कैलरिं हसकलिन्कलरिलरि हसकलिन् सकलरिलरिसकलिन्कलरि हिं हसकलिं सकलरिं रिं कैलिं हसलिं सकलरिं रिं कैलरिं हसकः सकलरिं

हसकहलरिं सकलहिं ह्रीं केलरिं हसकलहिं सकलरिं कमलात्मक मन्त्र ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदप्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः महा। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं, श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद्ध श्री श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं लक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद, प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिदप्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद्ध प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसीद श्रीं ह्रीं महा श्रीं महालक्ष्मे नमः हं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसिद प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महलक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदप्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसिद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः ॐ श्रीं ह्रीं श्रीं कमले कमलाले प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मे नमः